अथ 370तमः सर्गः। ततो हतान् राक्षसपुङ्गवांस्तान् देवान्तकादित्रिशिरोतिकायान् रक्षो गणास्तत्र हता वसिष्ठास्ते रावणाय त्वरिताः शशंसुः। ततो हतांस्तान् सहसा निशम्य राजा महाबाष्पपरिप्लुताक्षः पुत्रक्षयम् भ्रातृवधम् च घोरम् विचिन्त्य राजा विपुलम् प्रदध्यौ। ततस्तु राजानमुदीक्ष्य दीनम् शोकार्णवेशम् परिपुप्लुवानाम् रथर्षभो राक्षसराजसूनुस्तमिन्द्रजिद्वाक्यमिदम् बभाषे न तातमोऽहम् परिगन्तुमर्हसे यथेन्द्रजिज्जीवति नैरृतेषा नेन्द्रारिबाणाभिहतो हि कश्चित् प्राणान् समर्थः समरेऽभिपातुम् पश्याद्य रामम् सह लक्ष्मणेन मद्बाणनिर्भिन्न विकीर्णदेहम् गतायुषम् भूमितले शयानम् शितैः शरैराचित सर्वगात्रम् इमाम् प्रतिज्ञाम् शृणु शक्रशत्रोः सुनिश्चिताम् पौरुषदैवयुक्ताम् अद्यैव रामम् सह लक्ष्मणेन सन्तर्पयिष्यामि शरैरमोघैः अद्येन्द्रवैवस्वत विष्णुरुद्रसाध्याश्च वैश्वानरचन्द्रसूर्याः द्रक्ष्यन्ति मे विक्रममप्रमेयम् विष्णोरिवोग्रम् बलियज्ञवाटे स एव मुक्त्वा त्रिदशेन्द्रशत्रुरापृच्छ्य राजानमदीनसत्त्वः समारुरोहानिलतुल्यवेगम् रथम् खरश्रेष्ठसमाधियुक्तम् समास्थाय महातेजा रथम् हरिरथोपमम् जगाम सहसा तत्र यत्र युद्धमरिन्दमः तम् प्रस्थितम् महात्मानमनुजग्मुर्महाबलाः संहर्षमाणा बहवो धनुः प्रवरपाणयः गजस्कन्धगताः केचित् परमवाजिभिः व्याघ्रवृश्चिकमार्जारखरोष्ट्रैश्च भुजङ्गमैः वराहैश्वापदैः सिंहैर्जम्बुकैः पर्वतोपमैः काकहंसमयूरैश्च राक्षसा भीमविक्रमाः प्रासपट्टिशनिस्त्रिंश परश्वधगदाधराः भुषुण्डिमुद्गरायष्टिशतघ्नीपरिघायुधाः सशङ्खनिनदैः पूर्णैर्भेरीणाम् चापि निस्वनैः जगाम त्रिदशेन्द्रारिराजिम् वेगेन वीर्यवान् सशङ्खशशिवर्णेन छत्रेण रिपुसूदनः रराजप्रतिपूर्णेन नभश्चन्द्रमसा यथा बीज्यमानस्ततो वीरो हैमैर्हेमविभूषणः चारुचामरमुख्यैश्च मुख्यः सर्वधनुष्मताम् स तु दृष्ट्वा विनिर्यान्तम् बलेन महतावृतम् राक्षसाधिपतिः श्रीमान् रावणः पुत्रमब्रवीत् त्वमप्रतिरथः पुत्र त्वया वै वासवोजितः किम् पुनर्मानुषम् धृष्यम् निहनिष्यसि राघवम् तथोक्तो राक्षसेन्द्रेण प्रत्यगृह्णन् महाशिषः ततस्त्विन्द्रजितालङ्का सूर्यप्रतिमतेजसा प्रराजा प्रतिवीर्येण द्यौरिवार्केण भास्वता स सम्प्राप्य महातेजा युद्धभूमिमरिन्दमः स्थापयामास रक्षांसि रथम् प्रति समन्ततः ततस्तु हुतभोक्तारम् हुतभुक्सदृशप्रभः जुहुवे राक्षसश्रेष्ठो विधिवन्मन्त्रसत्तमैः सह विर्लाजसत्कारैर्माल्यगन्धपुरस्कृतैः जुहुवे पावकम् तत्र राक्षसेन्द्रः प्रतापवान् शस्त्राणि शरपत्राणि समिधोऽथ बिभीतकाः लोहितानि च वासांसि स्रुवम् कार्ष्णायसम् तथा स तत्राग्निम् समास्तीर्य शरपत्रैः सतोमरैः छागस्य कृष्णवर्णस्य गलम् जग्राह जीवतः सकृदेव समिद्धस्य विधूमस्य महार्चिषः बभूवुस्तानि लिङ्गानि विजयम् यान्यदर्शयन् प्रदक्षिणावर्तशिखस्तप्तकाञ्चन सन्निभः हविस्तत्प्रतिजग्राह पावकः स्वयमुत्थितः सोऽस्त्रमाहारयामास ब्राह्ममस्त्रविशारदः धनुश्चात्मरथम् चैव सर्वम् तत्राभ्यमन्त्रयत् तस्मिन्नाहूयमानेऽस्त्रे हूयमाने च पावके
सार्कग्रहेन्दुनक्षत्रम् वितत्रासनभस्थलम् स पावकम् पावकदीप्ततेजाहुत्वा महेन्द्रप्रतिमप्रभावः स चापबाणासि रथाश्वसूतः खेऽन्तर्दधेत्मानमचिन्त्य वीर्यः ततो हयरथाकीर्णम् पताकाध्वजशोभितम् निर्ययौ राक्षसबलम् नर्दमानम् युयुत्सया केशरैर्बहुभिश्चित्रैस्तीक्ष्णवेगैरलङ्कृतैः तोमरैरङ्कुशैश्चापि वानराञ्जघ्नुराहवे रावणिस्तु सुसङ्क्रुद्धस्तान्निरीक्ष्य निशाचरान् हृष्टा भवन्तो युध्यन्तु वानराणाम् जिघांसया ततस्ते राक्षसाः सर्वे गर्जन्तो जयकाङ्क्षिणः अभ्यवर्षंस्ततो घोरम् वानराञ्छरवृष्टिभिः स तु नालीकनाराचैर्गदाभिर्मुसलैरपि रक्षोभिः संवृतः सङ्ख्ये वानरान् विचकर्षः ते वध्यमानाः समरे वानराः पादपायुधाः अभ्यवर्षन्त सहसा रावणिम् शैलपादपैः इन्द्रजित्तु तदा क्रुद्धो महातेजा महाबलः वानराणाम् शरीराणि व्यधमद्रावणात्मजः शरेणैकेन च हरीन्नव पञ्च च सप्त च बिभेद समरे क्रुद्धो राक्षसान् सम्प्रहर्षयन् सशरैः सूर्यसङ्काशैः शातकुम्भविभूषणैः वानरान् समरे वीरः प्रममाथ सुदुर्जयः ते भिन्नगात्राः समरे वानराः शरपीडिताः पेतुर्मथितसङ्कल्पाः सुरैरिव महासुराः ते तपन्तमिवादित्यम् घोरैर्बाणगभस्तिभिः अभ्यधावन्त सङ्क्रुद्धाः संयुगे वानरऋषभाः ततस्तु वानराः सर्वे भिन्नदेहा विचेतसः व्यथिता विद्रवन्ति स्म रुधिरेण समुक्षिताः रामस्यार्थे पराक्रम्य वानरास्त्यक्तजीविताः नर्दन्तस्ते निवृत्तास्तु समरे सशिलायुधाः ते द्रुमैः पर्वताग्रैश्च शिलाभिश्च प्लवङ्गमाः अभ्यवर्षन्त समरे रावणिम् समवस्थिताः तम् द्रुमाणाम् शिलानाम् च वर्षम् प्राणहरम् महत् व्यपोहत महातेजा रावणिः समितिञ्जयः ततः पावकसङ्काशैः शरैराशीविषोपमैः वानराणामनीकानि बिभेद समरे प्रभुः 18 शरैस्तीक्ष्णैः स विद्वागन्धमादनम् विव्याधनवभिश्चैव नलम् दूरादवस्थितम् सप्तभिस्तु महावीर्यो मैन्दम् मर्मविदारणैः 5 गजम् विव्याधसंयुगे जाम्बवन्तम् तु 10 30 च सुग्रीवमृषभम् चैव सोऽङ्गदम् द्विविधम् तथा घोरैर्दत्तवरैस्तीक्ष्णैर्निष्प्राणानकरोत्तदा अन्यानपि तथा मुख्यान् वानरान् बहुभिः शरैः अर्दयामास सङ्क्रुद्धः कालाग्निरिव मूर्च्छितः सशरैः सूर्यसङ्काशैः सुमुक्तैः शीघ्रगामिभिः वानराणामनीकानि निर्ममन्थमहारणे आकुलाम् वानरीम् सेनाम् शरजालेन पीडिताम् हृष्टः स परया प्रीत्या ददर्श क्षतजोक्षिताम् पुनरेव महातेजा राक्षसेन्द्रात्मजो बली संसृज्य बाणवर्षम् च शस्त्रवर्षम् च दारुणम् ममर्दवानरानीकम् परितस्त्विन्द्रजिद्बली स्वसैन्यमुत्सृज्य समेत्यतूर्णम् महाहवे वानरवाहिनीषु अदृश्यमानः शरजालमुग्रम् ववर्षनीलाम्बुधरो यथाम्बु ते शक्रजिद्बाणविशीर्णदेहा मायाहता विस्वरमुन्नदन्तः रणे निपेतुर्हरयोद्रिकल्पा यथेन्द्रवज्राभिहता नगेन्द्राः ते केवलम् सन्ददृशुश्चिताग्रान् बाणान् रणे वानरवाहिनीषु मायाविगूढम् च सुरेन्द्रशत्रुम् न चात्र तम् राक्षसमप्यपश्यन् ततः स रक्षोऽधिपतिर्महात्मा सर्वादिशो बाणगणैः शिताग्रैः प्रच्छादयामास रविप्रकाशैर्विदारयामास च वानरेन्द्रान्
सशूलनिस्त्रिंशपरश्वधानि व्याविर्धदीप्तानलसप्रभाणि स विस्फुलिङ्गोज्ज्वलपावकानि ववर्षतीव्रम् प्लवगेन्द्रसैन्ये ततोज्ज्वलनसङ्काशैर्बाणैर्वानरयूथपाः ताडिताः शक्रजिद्बाणैः प्रफुल्ला इव किंशुकाः तेऽन्योन्यमभिसर्पन्तो निनदन्तश्च विस्वरम् राक्षसेन्द्रास्त्रनिर्भिन्ना निपेतुर्वानरऋषभाः उदीक्षमाणा गगनम् केचिन्नेत्रेषु ताडिताः शरैर्विविशुरन्योन्यम् पेतुश्च जगतीतले हनूमन्तम् च सुग्रीवमङ्गदम् गन्धमादनम् जाम्बवन्तम् सुषेणम् च वेगदर्शिनमेव च मैन्दम् च द्विविधम् नीलम् गवाक्षम् गवयम् तथा केसरिम् हरिलोमानम् विद्युद्दंष्ट्रम् च वानरम् सूर्याननम् ज्योतिर्मुखम् तथा दधिमुखम् हरिम् पावकाक्षम् नलम् चैव कुमुदम् चैव वानरम् प्रासैः शूलैः शितैर्बाणैरिन्द्रजिन्मन्त्रसंहितैः विव्याधहरिशार्दूलान् सर्वांस्तान् राक्षसोत्तमः स वै गदाभिर्हरियूथमुख्यान् निर्भिद्य बाणैस्तपनीयवर्णैः ववर्ष रामम् शरवृष्टिजालैः स लक्ष्मणम् भास्कररश्मिकल्पैः स बाणवर्षैरभिवृष्यमाणो धारानिपातानि वतानचिन्त्य समीक्षमाणः परमाद्भुतः श्रीरामस्तदा लक्ष्मणमित्युवाच असौ पुनर्लक्ष्मण राक्षसेन्द्रो ब्रह्मास्त्रमाश्रित्य सुरेन्द्रशत्रुः निपातयित्वा हरिसैन्यमस्माञ्छितैः शरैरर्दयति प्रसक्तम् स्वयम्भुवा दत्तवरो महात्मा समाहितोऽन्तर्हित भीमकायः कथम् नु शक्यो युधि नष्टदेहो निहन्तुमध्येन्द्रजिदुद्यतास्त्रः मन्ये स्वयम्भूर्भगवानचिन्त्यस्तस्यैतदस्त्रम् प्रभवश्च योऽस्य बाणावपातम् त्वमिहाद्य धीमन्मया सह व्यग्रमनाः सहस्व प्रच्छादयत्येष हि राक्षसेन्द्रः सर्वादिशः सायकवृष्टिजालैः एतच्च सर्वम् पतिताग्र्यशूरम् न भ्राजते वानरराजसैन्यम् आवान्तु दृष्ट्वा पतितौ विसञ्ज्ञौ निवृत्तयुद्धौ हतहर्षरोषौ ध्रुवम् प्रवेक्ष्यत्यमरारिवासमसौ समासाद्य रणाग्र्यलक्ष्मीम् ततस्तु ताविन्द्रजितोऽस्त्रजालैर्बभूवतुस्तत्र तदा विशस्तौ स चापि तौ तत्र विषादयित्वा ननादहर्षाद्युधिराक्षसेन्द्रः ततस्तदा वानरसैन्यमेवम् रामम् च सङ्ख्ये सह लक्ष्मणेन विषादयित्वा सहसा विवेश पुरीम् दशग्रीवभुजाभिगुप्ताम् संस्तूयमानः स तु यातु धानैः पित्रे च सर्वम् हृषितोऽभ्युवाच इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 370तमः सर्गः।